सर्वेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः गुरोरङ्घ्रिपद्मे मनसेन लग्नं ततः किं क्षमामण्डले भूपालवृन्दैः सदा सेवितं यस्य पादारविन्दं गुरोरङ्घ्रिपद्मे मनसेन लग्नं ततः किं मुखेनैव वित्तेषु युक्तः गुरोरङ्घ्रिपद्मे मनसेन लग्नं ततः किं अरण्ये निवासः सदेहे च कार्यः सदेहे मनोवद्दयेने अनार्ये गुरोरङ्घ्रिपद्मे मनसेन लग्नं निगमध्यमर्जितविद्युदाभिविभासितं प्रातरे महिमानसाकाये गुरुपादुकं भावये गुरुपादुकं पंच ऋषिगदेहमनश्चतुष्करपरस्परं पंचभूतसमाहितमुखेतरं पंचकोशगुण